Subscribe. नमो नमः। प्रदोषव्रतस्य महत्त्वम्। अस्मिन् दिने कार्तिकमासस्य अन्तिमः उपवासः भवति। अस्मिन् दिने शुभकालस्य पूजाविधिस्य च पालनम् अतीव महत्त्वपूर्णं मन्यते। अयं दिवसः शिवस्य अतीव प्रियः अस्ति। प्रतिमासं द्विवारम् आगच्छति। अस्मिन् समये अयम् उपवासः 13 नवम्बर् दिनाङ्के भविष्यति। ज्योतिषस्य दृष्ट्या प्रदोषस्य महत्त्वं विशेषम् अस्ति। अस्मिन् दिने उपवासं कृत्वा सत्यभक्त्या शिवकुटुम्बं पूजयति स शाश्वतं फलं प्राप्नोति, अपि च जीवनं सुखी एव तिष्ठति। सूर्योदयस्य उपवासस्य दिवसः स्वयमेव शुभः भवति। अयं दिवसः भगवतः शिवस्य मातुः पार्वत्याः च आराधनाय समर्पितः अस्ति। अस्मिन् दिने